अथ सप्तमोऽध्यायः। श्रीपादमहिमवर्णनम्। नामधारक उवाच। साधूनुद्धर्तु कामोऽथ कुतो लीलाविहार्यभूत्। अदृश्यो भगवांस्तत्तु श्रोतुमिच्छामि सादरम्। सिद्ध उवाच। अतीन्द्रियोऽपि दृश्योऽत्र भूत्वा लीलात्मना पुनः। अवतारप्रसङ्गेन जातो दृश्य इदं शृणु। तत्राभूच्छान्दसः कश्चिदम्बिका नाम तद्वधूः। कुपुत्रं सुषुवे दैवात् स्तब्धं हीनमतिं जडं। वर्णधर्मोपनीतं तं सावित्र्युच्चारणाक्षमं। ताडयन्तं निवार्याः स्वपतिं वैदिकं वधूः। भोजडोर्भोष्मवद्योनेरेवालं खेदहेतुना। ताडनेन त्यजाम्यस्मिंस्ताडिते सून् सुधीरिति। सोऽप्यजाकण्ठकुचवत्तं मत्वा श्रुत्य तद्वचः। तूष्णीं तस्थौ ततो विप्रः कालेनाल्पीयसामृतः। तत्र पुत्रान्विता माता जीवनं याचनयाकरोत्। काले याते कियत्येवं निन्दां चक्रुर्द्विजोत्तमाः। सूर्यर्च्यजैषा वृत्तिस्ते गर्ह्यास्माकं न रोचते। इतो व्रजत्यजासून्वा तैरित्युक्तो नदीं ययौ। कृष्णाविष्टं समं मात्रा मर्तुकामं विलोक्यतौ। निषिध्योचेनुकम्पार्द्रश्रीपादस्थिरवास्यसौ। साहसं मा कुरु ब्रह्मन्नात्महत्या हि दुर्वहा। भवे भवेऽप्यतोऽत्रैव सम्प्राप्तसहनं वरम्। ब्राह्मण्युवाच। प्राज्ञोद्भूतकुपुत्रत्वहेतुनैवाखिला हि मां। धिक्कुर्वन्त्यपि नेक्षन्ति तत्किं कार्यमतः परम्। श्रीपाद उवाच। हत्यया लिप्यसेऽग्रेतो दुःखं निस्तीर्य दैविकं। शिवतोषात्सु पुत्रस्ते भविष्यति भवान्तरे। ब्राह्मण्युवाच। त्वयोक्तं साध्वहं कुर्यां तथैव तु कथं भवेत्। शिवतोषः पुरा केन कृतः श्रावय विस्तरात्। श्रीपाद उवाच। उज्जयिन्यां पुरा चन्द्रसेनराजसखो लभत। मणिभद्रः शिवाच्छैवश्चिन्तामणिमभीष्टदम्। तं ज्ञात्वार्घादिना लभ्यं युद्धायाभ्यागतान् नृपान्। श्रुत्वाप्येकाग्रचित्तोऽसौ प्रदोषे पूजयच्छिवम्। मन्दानङ्गप्रदोषे तं मणिं भूपं तथाविधं। दृष्ट्वा गोपसुतास्तद्वत् स्वाङ्गणे चक्रुरर्चनम्। गोप्यो निवार्य पत्राद्यैर्लिङ्गकल्पनयोपलं। भजतो निन्युरत्तुं तांस्तस्थौ तत्रैकबालकः। प्रसह्याप्युद्धृतोर्चां स मात्रोद्वास्यापतद्भुवि।
शम्भुपूजाभङ्गभिया निर्विण्णो मर्तुमुद्यतः तद्भावं विश्वसाक्षीशो ज्ञात्वा विष्कृत्य शोभनं स्वं रूपं बालमाश्वास्य वरं वृण्विति तं जगौ बालोऽपि दिव्यरूपं तं नत्वोचे भुवनेश्वर मात्रोत्सृष्टात्र ते पूजा तन्मन्तुं क्षन्तुमर्हसि। शिव उवाच भक्त्या सायुज्य भाङ्मेसि कृतं मात्रा त्वबोधतः नायं मन्तुः सापि भूयाद्विष्णुमातार्चने क्षणात् इत्युक्त्वान्तर्दधे सोऽभूद्भास्वल्लिङ्गं य आगताः त ऊचुः पुण्यश्लोकार्थं दोषाप्यर्कोऽत्र तिष्ठति धन्येन सह योद्धव्यं नास्माभिरिति ते नृपाः निश्चित्य स्निग्धभावेन तौ द्रष्टुं सर्व आययुः पूजां कृत्वापि राट्द्योतहेतुं निश्चित्य तैः सह नृपैर्गोपाङ्गणं गत्वा प्रापलिङ्गे क्षणान्मुदम् श्रुत्वा गोपमुखात् सर्वं तुष्टास्तस्मै नृपाश्रियं दत्त्वा गोपाधिपत्यं च स्वं स्वं स्थानं ययुर्मुदा सा तु प्रेत्य यशोदाख्या गोपी भूत्वा हरिं सुतं प्रापेशतोषात्तस्मात् ते तथा भूयाच्छिवार्चनात्। ब्राह्मण्युवाच कष्टाद्दैवाच्छिवे तुष्टे फलं भाव्यधुना मुना कष्टेनायुः कथं लङ्घ्यं मातृत्वेनावमामतः इत्यशाठ्यं सकारुण्यं श्रुत्वा प्रीतो दयार्द्रधीः ओमित्युक्त्वा दधौ पाणिं दुष्प्रापं मूर्खमूर्धनि सहसा गीष्पतिसमो बभूव श्रुतिशास्त्रवित् मातृभक्तौ विनीतं तं नियुज्याहाम्ब मे शृणु विस्मृत्याकमनेनेश पूजयायुः क्षयं कुरु पुत्रो भावि भवे मादृक् ते भविष्यति वा इति साप्यत्यर्थं प्रहृष्टा तदाज्ञया सह सूनुना ग्रामं गत्वेशमानर्च विद्वन्मान्यसुतान्विता मादृङ्नान्यो भवेयं चेन्नास्याः पुत्रो मृषा वचः अतोऽवतीर्य तत्कुर्यामित्यमंस्ताज ईश्वरः कृतावतारसङ्कल्पः कार्यानन्त्यान्न सोऽत्यजत् लीलाङ्गं तत्र भजतामदृश्योऽप्यस्ति कामदः नामधारक उवाच सङ्कल्पवान् कथं कार्ये पूर्णेऽप्यन्यो भवत् कथं स्थित्वाद्यधाम्ना दृश्योऽपि भजतां कामदः कथं सिद्ध उवाच कार्यानन्त्याद्विश्वबीजे सङ्कल्पानन्त्यमव्यये नृणां कलिमलान्धानां सत्प्रत्यक्षोऽप्यदृश्यवत् प्राग्वृत्तं शृण्वदृष्टेऽस्मिन् द्विजः कश्चित् कुटुम्ब्यभूत् धीमान्द्यात्स वणिग्वृत्तो
श्रीपादाङ्घ्र्यर्पितान्तरः व्यापारे मेधिलाभश्चेद्भूयात्तदनुसारतः कुर्यां कुरुपुरे विप्रभोजनं श्रीशतुष्टये इत्युक्त्वागात् स्मरन् श्रीशं व्यापारार्थं ततो धनं लेभे भूरि तदादाय ययौ सङ्कल्पसिद्धये मार्ग एकाकिनं यान्तं तं सार्थं प्रेक्ष्य तस्कराः सुहृत्तया तदनुगा भूत्वा तं विजने हनन् तदैव सहसा तत्र श्रीपादशूलपात्रधृक् प्राप्यताञ्छितधारेण त्रिशूलेन जघानसः एकस्तमेत्य शरणं प्रोचे चोरधिया तु नो सङ्गीभूतोऽस्मि मां ज्ञात्वा यथेष्टं कुरु भो प्रभो श्रीपादोऽपि सकारुण्यां श्रुत्वोक्तिं विमलान्तरं ज्ञात्वा तं योजयामास तद्रक्षायै कृपार्द्रधीः कबन्धे तच्छिरः कृत्वा भस्माक्तं जलमन्त्रितं सजीवं तं द्विजं कृत्वा क्षणादन्तर्दधे स तु ससुप्तोत्थितवद्बुद्ध्वा दृष्ट्वा चोरान् मृतान् द्विजः हतशेषमुखात् सर्वं श्रुत्वा खिन्नान्तरोऽभवत् कृत्वा तु मत्कृते कृच्छ्रं जातोऽयं चोरगोचरः सर्वदाराधितो दैवान्नायं मे दृष्टिगोचरः इत्युक्त्वा धनमादाय गत्वा कुरुपुरं द्विजः चतुस्सहस्रसद्विप्रभोजनं श्रद्धया व्यधात् ततः श्रीशप्रसादात् स सिद्धिं प्रापोभयीं द्विजः इत्याद्या भूरिशो वृत्ताः सत्यदृश्येऽपि तत्कथाः प्रत्यक्षस्तु सतां तत्र कच्चराणां त्वगोचरः सोऽप्यन्यत्रावतीर्यात्र स्वरूपेणेष्टकामदः वेदयज्ञतपोदानप्रदिष्टफलतोऽधिकं श्रीपादाधिष्ठितस्थानवासिनां द्राक्फलं लभेत यत्र कुत्रापि ये केचित् श्रीपादाङ्घ्रिसरोरुहे संस्मरन्त्यपि तेभ्यः स कामानिष्टान् ददात्यलम् इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते ज्ञानयोगे श्रीपादमहिमवर्णनं नाम सप्तमः अवधूतचिन्तन श्री गुरुदेव दत्त।